वयगुं सोमव्रते तव मनस्तनूकुबिभ्रतः प्रजावन्तः सचेमहि एकते रुद्रभागः सहस्रस्राम्बिकया तञ्जुखस्वस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमरीमश्चवदेवं त्र्यम्बकं जथानो वस्य सस्करद्यथानः श्रेयसस्करद्यथानो व्यवसाययात् भेखजमसि भेखजं गवेश्वाय पुरुखाय भेखजं सुखमेखाय मेत्र्याय त्र्यम्बकं जजामहे सुगन्धिपुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिपतिवेदनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतते रुद्रावसन्तेन परो मूजवतोतिः अवतत धन्वापि नागावसः कृतिवासा अहिगुंसनः शिवोतिः त्रयायुखमदग्नेः कश्यपस्य त्रयायुखम् जदेवे पुत्र्यायुखं तन्नो अस्तु त्रयायुखम् शिवो नामासि स्वधितिस्ते पिता नमस्ते अस्तु मामाहिगुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्त्वाय सुवीर्याय